समर्पयेत्। देहोऽयं साधनं मुक्तिर्न भोगमार्गसाधनं। दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः। नैव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये। कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्बनम्। सर्वमिदं हि सत्सङ्गात् लभ्यते निश्चितं जनैः। अथ सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। सत्सङ्गस्थापितस्तस्मात् सेव्योऽयं परब्रह्मणा। स्वामिनारायणेनेह साक्षादेवावतीर्य च। सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति। शास्त्रं सत्सङ्गदीक्षेति शुभाशयाद्विरच्यते। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः। सत्यस्य च गुरुसङ्गः सच्छास्त्राणां तथैव च। विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम्। कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोऽचलः। सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। शास्त्रेऽस्मिन् ज्ञापिता स्पष्टम् आज्ञोपासनपद्धतिः। परमात्मा परब्रह्म सहजानन्ददर्शिता। सत्सङ्गाधिकृता सर्वे सुखाधिकारिणः। सर्वे हा ब्रह्मविद्यायां कार्यश्चैव नरास्तथा। नैवन्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः। स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। सर्ववर्णगता सर्वानाय सर्वे नरास्तथा। सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः। न्यूनाधिकता कार्या वर्णाधारेण करिचित्। त्यक्त्वा स्ववर्णमानं च सेवाकार्यामितः समैः। जात्या नैव महान् कोऽपि नैव न्यूनस्तथायकः। जात्या क्लेशो न कर्तव्यं सुखं सत्सङ्गमाचरेत्। सर्वेऽधिकारिणो मोक्षे गृहीणस्या गिरोऽपि च। सन्न्यूनाधिकता तत्र सर्वे भक्त्या यतः प्रभोः। स्वामिनारायणेनन्यदृढपरमभक्तये। गृहीत्वाश्रयदीक्षाया मन्त्रं सत्सङ्गमाप्नुयात्। तथ्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयसुखी। अक्षरगुरुयोगेन स्वामिनारायणाश्रयात्। आश्रयेन् सहजानन्दं हरिं ब्रह्माक्षरं तथा। गुणातीतं गुरुं प्रीत्या मुमुक्षुस्वात्ममुक्तये। काशजां द्विगुणां मालां कण्ठे सदैव धारयेत्। सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा। गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवेत्। तत्त्वतो ब्रह्मविद्यायां साक्षात्कारो हि जीवने। रोत्तमो निर्विकल्पश्च निश्चयं परमात्मनः। न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना। नैवाग्निकत्वतो भक्तिं परमानन्दं प्रापणम्। नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना। अतः समाश्रये नित्यं प्रत्यक्षमक्षरं गुरुं। सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम्। सर्वदुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिभिः सदा। अनेकरोगदुःखानां कारणं व्यसनं यतः।
सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मत्पुरारे सपक्षिणां केषाञ्चित् जीवजन्तूनां हिंसाकार्या न करिचित् अहिंसा परमो धर्मो हिंसा स्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितम्। यागार्थमप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यत्नशेषं च वापि देव निवेदितम् मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रिते जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च संस्थाकीर्तिधनद्रव्य स्त्रीपुरुषादिकाप्तये मानेषा क्रोधकस्यापि हिंसां नैव समाचरेत् मनसा वचसा वापि कर्मणा हिंसने कृते तस्थितो दुःख्यते नूनं स्वामिनारायणो हरिः आत्मघातोऽपि हिंसैव न कार्योत कदाचन पदनगरबन्धाध्ये द्विषवक्षादिभिस्तथा दुःखलज्जा भयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चित् हिरण्यान्न स्वं न वा परम् तीर्थेऽपि नैव कर्तव्यमात्मघातो मुमुक्षुभिः नैवाविमोक्षपुण्याप्तिभावात् कार्यस्तत्र च भगवान् सर्वकर्तासि दयालुः सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान् कुरुते यद्विहिता तमेव तत्सदा प्रारब्धं नेतरिच्छैव स एव तारको मम नूनं नक्ष्यन्ति मे विघ्ना पापदोषाश्च दुर्गुणाः नूनं
प्रियं प्रसीदे च शुद्धिमते जने हरिः सत्सङ्गिभिः प्रबोद्धव्यं पूर्वं सूर्योदयात् सदा ततः स्नानादिकं कृत्वा गन्तव्यं